ऋणग्रस्तऋणविमोचनार्थम् अङ्गारकस्तोत्रमन्त्रः। स्कन्द उवाच ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्। ब्रह्म उवाच वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। श्री अंगारकमन्त्रस्य श्री गौतम ऋषिः अनुष्टुप् छन्दः। अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानं रक्तमाल्याम्बरधरः शूलशक्ति गदाधरः। चतुर्भुजो मेषगतो वरदश्च धरासुतः। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानं कृपाकरः। धरात्मजः कुशः भूमो भूमिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। दृष्टेः कर्ता च हर्ता च सर्वदैवश्च पूजिता। फलश्रुति एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोत्यः संशयः। अंगारकमहीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते ममाशेष ऋणमाशु विनाशय। रक्तगन्धश्च पुष्पैश्च धूपदीपैर्गुडोदनैः मङ्गलं पूजयित्वा तु मङ्गलानि सर्वदा। 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदग्रतः। ताश्च प्रमार्जयेत् पश्चात् वामपादेन संस्पृशन्। मूलमन्त्रम् अंगारक महीपुत्र भगवान् भक्तवत्सला नमोऽस्तु ते ममाशेष ऋणमाशु विमोचय। एवं कृतेन सन्देहो ऋणं हित्वा धनी भवेत् महतीं श्रियमाप्नोति ह्यपरो धनधो युवा। अर्घ्यं भूमिपुत्र महातेज स्वेदोद्भव पिनाकिनः ऋणार्तस्त्वां प्रपन्नोऽस्मि गृहनर्घ्यां नमोऽस्तु ते। इति श्री अंगारकस्तोत्र संपूर्णं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्।